पितापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी ततसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। अद्य रसगंगाधरे सग्रन्थः विचारणीयः अस्ति यत्र अभिनवगुप्तादिमतेन रसस्वरूपं प्रतिपादितम्। अभिनवगुप्तादि सम्मत रसस्वरूप प्रतिपादने पंडितराजः वेदांत प्रक्रियाम् आश्रयते इति गतदिने किंचित सूचितं। साक्षी पदार्थः कः इत्यपि प्रतिपादितं च। अद्य पूर्वं रसस्वरूप प्रतिपादकं यद वाक्यं रसगंगाधरे वर्तते तस्य प्रतिपदं व्याख्यानं पूर्वं उपस्थाप्यते। तदनन्तरं अस्य वाक्यस्य विवक्षितः यः अर्थः स प्रतिपादयिष्यते। तत्र अभिनवगुप्त सम्मतस्य रसस्य प्रतिपादकम् एतत् दीर्घं वाक्यं वर्तते। समुचित ललित सन्निवेश चारुणा काव्येन समर्पितैः सहृदय हृदयं प्रविष्टैः तदीय सहृदयता सहकृतेन भावना विशेष महिम्ना विगलित दुष्यंत रमणीत्वादिभिः अलौकिक विभावानुभाव व्यभिचारी शब्द व्यपदेश्यैः शकुन्तलादिभिः आलंबन कारणैः चंद्रिकादिभिः उद्दीपन कारणैः अश्रुपातादिभिः कार्यैः चिंतादिभिः सहकारिभिश्च संभूय प्रादुर्भावितेन अलौकिकेन व्यापारेण तत्काल निवर्तितानंदांशावरणा ज्ञानेन अतएव प्रमुष्ट परिमित प्रमातृत्वादि निज धर्मेण प्रमात्रा स्वप्रकाशतया वास्तवेन निजस्वरूपानंदेन सह गोचरीक्रियमाणः प्राग विनिविष्ट वासनारूपः रत्यादिः एव रसः इति वाक्यं वर्तते। अस्मिन् वाक्ये रस संज्ञा विधेया अस्ति। रसः उच्यते रस शब्देन
व्यपदिश्यते व्यवह्रियते। कः रसशब्देन व्यवह्रियते काव्ये तर्हि उच्यते रत्यादिः एव रसः। रत्यादयः नव स्थायी भावाः सन्ति, ते एव भावाः रसशब्देन व्यपदिश्यन्ते। कदा व्यपदिश्यन्ते? कीदृशाः रत्यादयः रसशब्देन कथ्यन्ते इति प्रतिपादयितुं रत्यादीनां विशेषणम् अत्र अनेकं प्रयुक्तम् अस्ति। अत्र रत्यादिः इति विशेष्य दलं वर्तते। रत्यादयः इत्यस्य स्थाने रत्यादिः इति एकवचनम् एव प्रायुङ्क्त पंडितराजः, अतः एकवचनम् एव आश्रीयते। रत्यादिः एव रसः। अत्र प्रश्नः भवति कस्य रत्यादिः रसः अस्ति? यः अनुकार्यः वर्तते वास्तविकः दुष्यन्तः, तस्य दुष्यन्तस्य शकुन्तलां प्रति या रतिः वर्तते सशृंगाररसः वर्तते। अनुकार्यगतः रत्यादिः रसः उच्यते। अथवा रामस्य दुष्यन्तस्य वा अनुकरणं यः रंगमंचे नटः करोति स दुष्यंत वेशधारी यः नटः तस्मिन् प्रतीयमानः यः वर्तते शकुन्तलादि विषयः रत्यादिः सरसः भवति इति द्वितीयः प्रश्नः। तृतीयः अथवा सहृदयाः ये काव्यं पठन्ति नाटकं च पश्यन्ति, अतः नाटकदर्शनेन काव्यपठनेन च सहृदयानाम् अभिव्यक्तः यः वर्तते रत्यादिः सरसः वर्तते। एवं अत्र त्रयः पक्षा भवन्ति। तत्र अभिनवगुप्तः अन्तिमम् एव पक्षं स्वीकरोति। सहृदयानामेव रत्यादिः रसः अस्ति। अतः कस्य रत्यादिः रसः इति प्रश्ने सति अभिनवगुप्तेन प्रतिपादितं यत् सहृदयस्यैव रत्यादिः रसः। अतः रत्यादिः अत्र सहृदयगतः ग्राह्यः, सामाजिकगतः ग्राह्यः अस्ति। यः काव्यं पठति
नाटकं पश्यति तस्मिन् विद्यमानः यः रत्यादिः स रसः उच्यते। स रत्यादिः काव्यपठनात् पूर्वं नाटकदर्शनात् पूर्वं सहृदयस्य अन्तःकरणे केन रूपेण तिष्ठति इति प्रश्नः यदा भवति तदा उत्तरं दीयते वासनारूपेण सूक्ष्मरूपेण संस्काररूपेण रत्यादिः सहृदयस्य अन्तःकरणे स्थितः भवति। अभिव्यक्तेः पूर्वं सहृदये संस्काररूपेण सूक्ष्मस्वरूपेण विद्यमानः रत्यादिः यः अस्ति स एव रसशब्देन व्यपदिश्यते। अतः रत्यादिः इत्यस्य विशेषणम् उच्यते प्राग् विनिविष्ट वासना रूपः। प्राक् पूर्वं काव्यपठनात् पूर्वं नाटकदर्शनात् पूर्वं विनिविष्टः विशेषरूपेण निविष्टः स्थितः विशेषरूपेण विनिविष्टा प्रविष्टा या वर्तते वासना संस्कारः तद्रूपः भवति। संस्कारः ज्ञानजन्यः भवति। यस्य वस्तुनः ज्ञानं भवति तस्य वस्तुनः संस्कारः अंतःकरणे चित्ते भवति। न्यायादिमते तु आत्मनि भवति, किन्तु अत्र वेदांत प्रक्रिया समाश्रिता वर्तते। अतः संस्कारः अंतःकरणस्य धर्मः वस्तुतः स आत्मधर्मः वस्तुतः नास्ति। ज्ञानजन्यः संस्कारः यः भवति तद्रूपः रत्यादि भवति। तर्हि एतेन सूचितं यत् लोकव्यवहारे यः नायकं यः नायिकां यः नायकं वा पश्यति, अतः नायक नायिकादि दर्शनेन तत्र रतिः लोके उद्बुद्धा भवति। रत्यादयः भावाः उद्बुद्धा भवन्ति। लोके व्याघ्रादि दर्शनेन भयादयः उद्बुद्धा भवन्ति, भयादयः जायन्ते। एवं अनेक जन्मानुभव जन्यः संस्कारः सहृदयस्य अंतःकरणे काव्यपठनात् नाटकदर्शनाच्च पूर्वमेव तिष्ठति। स सूक्ष्मरूपेण स्थितः भवति। स
वासनारूपः जः रत्यादिः स वासनारूपत्वेन रस इति न वक्तुं शक्यते। कदा स रसशब्देन उच्यते तर्हि अन्यत् विशेषणं दीयते। तो प्राग विनिविष्ट वासनारूपः रत्यादिः एव रसः यः रत्यादि पूर्वं संस्कार रूपेण सहृदयस्य अंतःकरणे तिष्ठति। पुनः स कीदृशः रत्यादिः रसः उच्यते तर्हि उच्यते गोचरी क्रियमाणः। गोचरः विषयः उच्यते। तो गोचरी क्रियमाणः विषयी क्रियमाणः अनुभूयमानः। यदा स रत्यादिः अनुभवस्य विषयः भवति, यथा केनचित् घटः ज्ञायते, स्वज्ञान विषयी क्रियते, गोचरी क्रियते, तदा उच्यते घटः केनचित् देवदत्तादिना गोचरी क्रियमाणः अस्ति। अत्र गोचरी क्रियमाणः विषयी क्रियमाणः इति शब्दार्थः वर्तते। विशेष रूपेण अत्र ज्ञातव्यं यत् विभावादीनां भावनया रत्यादि रूपा चित्तवृत्तिः सहृदय चेतसी उदेति। अतः उत्पन्नाया रत्यादि रूपा चित्तवृत्तिः भवति, सा विभावादि भावनाजन्या उत्पद्यते। सा चित्तवृत्तिः स्वच्छा भवति, निर्मला भवति। तस्यां वृत्तौ आत्मनः प्रतिबिंबं भवति। आत्मा चैतन्यं यद् वर्तते तत् रत्यादि रूपायां चित्तवृत्तौ प्रतिबिंबितं भवति। एवं चैतन्य प्रतिबिंब विशिष्टः यः रत्यादिः वर्तते स एव गोचरी क्रियमाणः इति शब्देन उक्तः। अत्र आनंद स्वरूपः यः आत्मा वर्तते तस्य प्रतिबिंबं रत्यादि रूपायां चित्तवृत्तौ भवति। अतः आनंद प्रतिबिंबितः आनंदः प्रतिबिंबितम् अस्ति येन यस्मिन् तादृशः रत्यादिः रसः अस्ति। अत्र गोचरी क्रियमाणः केन सह तर्हि उच्यते
अत्र केन सह तो निजस्वरूपानंदेन निजः निज पदेन अत्र सहृदयः ग्राह्यः सहृदय पदेन अत्र आत्मा चैतन्यं विवक्षितम् आत्मा यः आत्मनः स्वरूपं सहृदयस्य स्वरूपं वस्तुतः आनंद एव वर्तते। गतदिने सूचितं यत् आत्मा ब्रह्म वा सच्चिदानन्दः अस्ति। स अंतःकरण रूपाणाम् उपाधीनां विशेषणानां च भेदेन नाना मन्यते। तत्र अंतःकरणं यस्य विशेषणं भवति तेन विशेषणेन अंतःकरणेन अवच्छिन्नं चैतन्यम् अवच्छिन्नः आत्मा प्रमाता जीवः वा उच्यते। स प्रमाता अंतःकरणस्य प्रभावेन जडस्य अंतःकरणस्य प्रभावेन स्वयमेव जड़ इव भवति। अतः स पूर्वापरयोः स्मरणम् अनुसंधानं कर्तुं न प्रभवति, किंतु पूर्वापरस्य अनुसंधानम् अनुभव सिद्धं वर्तते। तर्हि केन पूर्वापरयोः अनुसंधानं क्रियते? यत् अहं पूर्वं बालः आसम्, इदानीम् अहं युवा वृद्धः अस्मि, तर्हि तत्र जीवातिरिक्तं साक्षी चैतन्यं स्वीक्रियते। यत् चैतन्यं पूर्वकृतस्य पश्चात्कृतस्य च सर्वस्य अनुसंधानं करोति, तत् साक्षी चैतन्यम् अपि नाना भवति। यतो हि साक्षी चैतन्यस्य उपाधिः अंतःकरणम् उच्यते। अंतःकरणं साक्षी चैतन्यस्य उपाधिः अस्ति। उपाधिः यः भवति स उपधेये चैतन्ये न स्वप्रभावं जनयति। अतः साक्षी चैतन्यं पूर्वापरयोः अनुसंधानं करोति। तो अंतःकरण भेदेन साक्षी चैतन्यम् अपि नाना वर्तते। यावन्तः सहृदयाः जीवाः सन्ति तत्र साक्षी चैतन्यम् अपि तत्र भवति। यस्य सूचनं द्वास्पर्णा सयुजा सखाया समानं वृक्षं परिसस्वजाते तयोरेकः पिप्पलं स्वादु अत्ति अनस्नन्नन्यो अभिचाकशीति इति श्रुत्या अस्ति। एतत् सूचितं वर्तते। एवं अंतःकरणेन उपहितम्
अंतःकरणः करणम् उपाधि यस्य तत् अंतःकरणोपाधिकं चैतन्यं साक्षी चैतन्यम् अस्ति एवं च अंतःकरण विशिष्टं चैतन्यं प्रमाता जीवश्च कथ्यते। इत्थम् अत्र आत्मनः वस्तुतः स्वरूपं वर्तते आनंदः, चित् चैतन्यं ज्ञानम्, किंतु अहम ज्ञानवान अस्मि, अहम सुखी अस्मि, आनंदवान अस्मि इति सर्वदा न अनुभूयते। आनंदस्य ज्ञानस्य च सर्वदा भानं न भवति। तत्र किं कारणं वर्तते? तर्हि कारण विचारे सति वेदान्ते कथितं यत् अविद्या शक्तिः अस्ति। अविद्या याः एव कार्याणि अंतःकरणादीनि सन्ति, अविद्या वशादेव ब्रह्म नाना रूपेण प्रतीयते। ऐसा अविद्या परिणामिनी अस्ति। अत्र अविद्यायां द्वे शक्ति स्वीकृते स्तः। एका शक्तिः आवरण शक्तिः अस्ति, द्वितीया वर्तते विक्षेप शक्तिः। अविद्या आत्मनः आनंदस्वरूपं ज्ञानस्वरूपम् आच्छादयति। अतः अविद्यायाः आवरण शक्त्या आवृतः आनंदः सर्वदा न प्रकाशते। अतएव अहम आनंदः इति सर्वदा अनुभवः न भवति। एवं अविद्यायां विक्षेप शक्ति या वर्तते तया असन्तः पदार्थाः प्रकाश्यन्ते। आकाशादयः अनन्ताः पदार्थाः प्रकाश्यन्ते। यथा नेत्रे यदा रोगः भवति, नेत्रपटलं रोगग्रस्तं भवति, तदा अनेके चंद्राः दृश्यन्ते। द्वौ चंद्रौ कदाचित् दृश्येते। यद्यपि चंद्रः एकः, किंतु नेत्रगत दोषवशात् तत्र नानात्व प्रतीतिः भवति। तथैव अविद्या या वर्तते सा एकस्मिन्नपि ब्रह्मणि नाना पदार्थान् अवभाषयति। विक्षेप शक्त्या तमः अंधकारः यथा
स्थितानपि घटपटादि रूपान् पदार्थान् आदृणोति प्रकोष्ठे सन्तः अपि घटपटादयः पदार्थाः न दृश्यन्ते तथैव आनंदस्वरूपोऽपि आत्मा अविद्यायाः आवरणशक्तेः प्रभावेन आनंदरूपेण सर्वथा नानुभूयते। अत्र काव्याध्ययन काले नाटक दर्शन काले तस्य आनंदांशावरणस्य निराशः भवति, अपसारणं भवति। ततः आत्मनः वास्तवं यत् स्वरूपं वर्तते स आनंदः प्रकटीभवति। तो अयं यः आनंदः वर्तते स निजं स्वरूपं वर्तते। सहृदयस्य वस्तुतः स्वरूपम् आनंदः अस्ति। तो निजं यत् वर्तते स्वरूपम् आनंदः तेन निजस्वरूपानंदेन सह गोचरीक्रियमाणः। निजस्वरूपं यत् वर्तते आनंदः तस्य आनंदस्य प्रतिबिंबं रत्यादि रूपायां चित्तवृत्तौ पतति। अतः आनंद प्रतिबिंब विशिष्टा या वर्तते रत्यादि रूपा चित्तवृत्तिः सा रस शब्देन उच्यते। तदेव अत्र प्रतिपाद्यते निजस्वरूपानंदेन सह गोचरी क्रियमाणः। स्वकीयं यत् स्वरूपं वर्तते सहृदयः यः अस्ति स एव आनंदः वर्तते आत्मरूपत्वेन। अतः निजस्वरूपानंदेन सह गोचरी क्रियमाणः निजस्वरूपानंद प्रतिबिंबेन विशिष्टः गोचरी क्रियमाणः। अर्थात निजस्वरूपानंदेन सह आनंदस्य प्रतिबिंबेन सह विशिष्टः यः रत्यादिः स वर्तते रसः। निजस्वरूपानंदः अयं यः अस्ति स कीदृशः अस्ति तर्हि उच्यते वास्तवेन निजस्वरूपभूतः आत्मस्वरूपभूतः यः वर्तते आनंदः स आनंदः वास्तवः अस्ति। यतो हि सांसारिक विषयेभ्यः यः आनंदः जन्यते स विषयजन्यत्वात् वस्तुतः स्वरूपभूतः नास्ति। वस्तुतः आनंदः त्रिधा भवति इति वक्तुं शक्यते। तत्र पुत्रधनादयः ये सन्ति
तो पुत्राः धनादयश्च आनंदजनकाः तदैव भवन्ति लोकव्यवहारदृशा यदा तत्र आत्मसंबंधः भवति। तो आत्मसंबंधात् पुत्रादयः आनंदम जनयन्ति अर्थात आनंदस्वरूपाः प्रतीयन्ते पुत्रादयः। यदि आत्मप्रतिकूलाः पुत्रादयः भवन्ति तदा आत्मसंबंधाभावेन ते दुःखरूपाः एव भवन्ति। तो धनपुत्रादयः ये सन्ति ते प्रथमानन्दकोटौ गणयितुं शक्यन्ते। एवं द्वितीयः आनन्दः भवति प्रियवस्तु यदा लभ्यते तदा सुखाकारा अंतःकरणवृत्तिः भवति। तो सुखाकारा अंतःकरणवृत्तिः भवति तदा अहं सुखी इति ज्ञानं भवति। तो एतद् आनन्दद्वयं यत् वर्तते प्रियवस्तु प्राप्तिजन्यम् एवं च पुत्रादयः ये आनन्दस्वरूपाः सन्ति ते सर्वे अवास्तवाः सन्ति। एवं पुत्रादि रूपः आनन्दः एवं च विषय प्रिय पदार्थ प्राप्त्या जन्या सुखाभिधाना चित्तवृत्तिः एतत् आनन्दद्वयं वास्तवं नास्ति। यतो हि आत्मसंबंधात् आनन्दरूपस्य आत्मनः संबंधात् एव अत्र आनन्दरूपता चित्तवृत्तौ अपि धनपुत्रादौ अपि प्रतीयते। अतः सर्वेषाम् आनन्दानां मूलं स्रोतः आत्मा एव वर्तते। अतः आत्मस्वरूपं प्राप्तः सर्वं परित्यजति। आनन्दस्य स्रोतः यः वर्तते यतः आनन्दः प्रस्फुटति तमेव लब्ध्वा स वस्तुतः आनंदी आनंदवान मुक्तः भवति। अतः निजं स्वरूपं वर्तते आत्मस्वरूपं यत् वर्तते स वास्तवः आनन्दः अस्ति। अतः उक्तं वास्तवे न निज स्वरूपे निज स्वरूपा नंदेन। अयं वास्तवः आनन्दः अस्ति निजं स्वरूपम्। कथं यतः अयं स्वप्रकाशः वर्तते। अयं आनन्दः स्वयं प्रकाशितः भवति। अन्ये आनन्दाः ये सन्ति पुत्रधनादयः ते तु स्वप्रकाश्याः न सन्ति। आत्मसंबन्धादेव तत्र आनन्दरूपतायाः प्रतिपत्तिः भवति। सुखाकारा या
चित्तवृत्ति वर्तते तद्रूपः आनन्दः अपि विषयप्रकाश्यः वर्तते। एवं तत्रापि आत्मप्रकाश्यता अस्ति, यतो हि आत्मा एव सर्वेषां जड़पदार्थानां इंद्रियादीनां प्रकाशकः अस्ति। तो स्वप्रकाशः यः भवति आनन्दः, नैसर्गिकः स्वतः यः आनन्दः स एव वास्तवः, न तु यत्किंचित् वस्तुलाभजन्यः अथवा बाह्याः पुत्रादयः वास्तवाः आनन्दाः सन्ति। तो निजस्वरूपानन्दः वास्तवः वर्तते। तत्र हेतुः अत्र उच्यते स्वप्रकाशतया। निजस्वरूपानन्दे स्वप्रकाशत्वम् एव वास्तवत्वस्य कारणं वर्तते। एतादृशः आनन्दः वास्तवः भवति। तो स्वप्रकाशतया स्वं प्रकाशयति, स्वसंबद्धम् अन्यम् अपि यः प्रकाशयति स स्वप्रकाशः। यथा प्रदीपः लोकव्यवहारदृशा आत्मानम् अपि प्रकाशयति, अन्यदपि घटपटादि वस्तु प्रकाशयति, तथैव आत्मा स्वं प्रकाशयति स्वसंबद्धम् अन्यदपि प्रकाशयति। तो स्वप्रकाशः अयं वर्तते निजस्वरूपभूतः सहृदयस्वरूपभूतः। अत्र यः वर्तते आनन्दः स वास्तवः अस्ति। तो स्वप्रकाशतया वास्तवेन निजस्वरूपानन्देन सह गोचरीक्रियमाणः प्राग् विनिविष्टवासनारूपः रत्यादिः एव रसः अस्ति। रत्यादिभिन्नः रसः नास्ति। पुनः स्वरूपानन्देन सह गोचरीक्रियमाणः इति उक्तं। गोचरीकरणक्रियायाः कर्ता कः वर्तते? कः निजस्वरूपेण आनन्देन सह प्राग्विनिविष्टवासनारूपं रत्यादिं गोचरीकरोति, तर्हि कर्तृपदं दीयते। प्रमात्रा प्रमाता यह वर्तते, अनुभवकर्ता यह सहृदयः वर्तते। तेन प्रमात्रा स्वप्रकाशतया वास्तवेन निजस्वरूपानन्देन सह गोचरीक्रियमाणः प्राग्विनिविष्टवासनारूपो रत्यादिः। अत्र प्रमात्रा इति पदं प्रयुक्तं। वेदांत मते प्रमाता कः इति पूर्वं प्रतिपादितं यत् अंतःकरणेन विशिष्टं चैतन्यं प्रमाता वर्तते। यत्र अंतःकरणस्य प्रभावः भवति स प्रमाता अस्ति। अत्र वर्तते सहृदय प्रमाता। तो प्रमात्रा सहृदयेन, किंतु अंतःकरण विशेषण
प्रभावितः अंतःकरण निष्ठ जड़त्व प्रभावितः स चैतन्य रूपः प्रमाता यह वर्तते स कदा रत्यादिं साक्षात् करोति तर्हि प्रमातु विशेषणं दत्तं वर्तते। प्रमुष्ट परिमित प्रमातृत्वादि निज धर्मेण प्रमातरी परिमित प्रमातृत्वं भवति। यथा प्रमाता सर्वं न जानाति जीवः सर्वं न जानाति तस्य प्रमातृत्वं तस्य जा प्रमा वर्तते सा परिमिता अस्ति सीमिता वर्तते। एवं प्रमातरी परिमितं प्रमातृत्वं यत् वर्तते एवं च तस्मिन् प्रमातरी यत् लौकिक सुखवत्वं लौकिक दुखवत्वं वर्तते प्रमातरी यत् अहम अस्य पुत्रः अस्य पिता अस्य पतिः इति रूपेण संबंधाः जे प्रमातरी सन्ति पुत्रादि संबंधाः तो एते सर्वे रसास्वाद काले प्रमुष्टाः भवन्ति। तत्र विगलिताः भवन्ति यतो हि तदानीं प्रमातरी अंतःकरणस्य प्रभावः न भवति। अंतःकरणं तदानीं प्रमातरी प्रभावं न जनयति। अतः स एव प्रमाता साक्षी रूपेण उदितः भवति। यतो हि अंतःकरणेन प्रभावितं चैतन्यं प्रमाता जीवः उच्यते अंतःकरणेन अप्रभावितं चैतन्यं साक्षी उच्यते। तो अत्र रसास्वाद समये तद्गतं यत् तद्गतः जः अंतःकरणस्य प्रभावः स निरस्तः भवति। अंतःकरणम् उपाधितया कार्यं करोति। अतः स एव जीवः तदानीं साक्षी रूपेण प्रकाशितः भवति। अतः अग्रे वक्ष्यति साक्षी भास्यः रसः साक्षी चैतन्येन आभास्यः प्रकाश्यः यः वर्तते रत्यादि स रसः इति अग्रे प्रतिपादयिष्यते। अत्र प्रमातृत्व शब्दस्य व्याख्यानं निष्कर्ष रूपेण वर्तते। अंतःकरणस्य यः वर्तते तत्र परिच्छेदः परिसीमनं तदेव अस्ति। अत्र प्रमातृत्वं प्रमातृत्वम् अंतःकरणेन परिच्छेदः अस्ति। तो अंतःकरणस्य प्रभावः तदानीं निरस्तः भवति। अतः अंतःकरणस्य परिच्छेदस्य निराशेन अर्थात अंतःकरणे या विशेषणता वर्तते सा निवृत्ता भवति। तत्प्रमुष्टः प्रकर्षेण मुष्टः
अर्थात मुषस्तेये चोरितः अपसारितः परिमित प्रमातृत्वादि निजः धर्मः सहृदयस्य संसारदशापन्नस्य सहृदयस्य निजः धर्मः यः वर्तते परिमित प्रमातृत्वं तत् तस्मिन् काले विगलितं भवति एवं अंतःकरण परिच्छेदस्य अंतःकरण प्रभावस्य निराशे सति यह प्रमाता साक्षी रूपेण प्रकाशितः भवति साक्षिणा एकीभूतः भवति तेन प्रमात्रा गोचरी क्रियमाणः तप्रमुष्ट परिमित प्रमातृत्वादि निज धर्मेण अत्र पुनः प्रश्नः भवति कस्मात् कारणात् परिमित प्रमातृत्वादयः धर्माः तदानीं न प्रतीयन्ते अंतःकरण प्रभावस्य निराशः कस्मात् कारणात् भवति अंतःकरण प्रभावे सत्येव अहम सुखी अहम दुखी अहम अस्य संबंधी अहम अस्य शत्रुः इत्यादयः प्रतीयन्ते अतः अंतःकरण परिच्छेदस्य समाप्तौ अपसारणे हेतुः कः तर्हि पदं दीयते अतएव पूर्वम् अस्मादेव कारणात् कस्मादेव कारणात् तर्हि तत्र उत्तरं विशेषण विधया उच्यते पुनः प्रमातुः विशेषणं कीदृशेन प्रमात्रा तत्काल निवर्तिता नंदांसा वर्णा ज्ञानेन तत्कालम तत्काले तस्मिन् काले निवर्तितम अपसारितम आनंदांशस्य आत्मनः स्वरूपं ज्ञानम आनंदश्च तत्कालं तस्मिन् समये निवर्तितं भवति अपसारितं भवति आनंदस्य आनंदरूपस्य अंशस्य आवरणम् अज्ञानं यस्य तेन प्रमात्रा तस्मिन् काले भवति प्रमातरी आनंदांशस्य आनंदः यह तस्य स्वरूपं वर्तते तस्य आवरणं भूतं यत् अज्ञानं वर्तते तत् अपसारितं भवति एवं वर्णाज्ञानेन रहितः यः भवति प्रमाता अतएव यस्मिन् परिमित प्रमातृभावस्य भवति प्रमोषः परिमित प्रमातृभावः विगलितः भवति अतः तत्काल निवर्तितानंदांसा वर्णाज्ञानेन अतएव तत्काल निवर्तितानंदांसा वर्णज्ञानत्वात् एव प्रमुष्ट परिमित प्रमातृत्वादि निज धर्मेण प्रमात्रा स्वप्रकाशतया वास्तवेन निजस्वरूपानंदेन सह गोचरी क्रियमाणः प्राग्विनिविष्ट रत्यादि रूपः रत्यादि एव रसः तत्काल इत्यनेन तस्मिन् काले
कस्मिन् काले तो कालः पूर्वं तत्र निर्दिष्टः, कालः पूर्वं निर्दिष्टः यत्र वर्तते कि भावना काले यदा काव्यार्थानां भावना भवति यतः भावनया भावनावशात् तस्मिन् भावना काले आत्मचैतन्यगतम् आनंद रूपस्य अंशस्य आवरकम् अज्ञानं तिरोहितं भवति। अतएव अज्ञाने तिरोहिते सति आनंदांशस्य आवरणभूते आवरके अज्ञाने निरस्ते सति अंतःकरणस्य परिच्छेदः यः वर्तते तत्र परिसीमनं यत् वर्तते तत्प्रमातुः अपसार्यते। एवं प्रमातृत्वादयः सर्वे निजधर्माः लोकदशायां ये धर्माः सुखित्व दुःखित्व तत्संबंधित्वादयः धर्मा ये सन्ति ते अपसार्यन्ते। तर्हि केन आनंदांशस्य आवरकम् अज्ञानम् अपसार्यते तर्हि उच्यते व्यापारेण। व्यापारः एकः वर्तते, तेन व्यापारेण आनंदांशः अपसार्यते। अयं व्यापारः कीदृशः अस्ति तर्हि उच्यते अलौकिकेन। अयं व्यापारः लोकोत्तरः वर्तते। लोके प्रसिद्धः लौकिकः, लोके न प्रसिद्धः अलौकिकः एकः व्यापारः भवति। स व्यापारः कः? ते केचन वदन्ति व्यञ्जना व्यापारः अस्ति, अन्ये वदन्ति वस्तुतः भावना एव। यथा रसचन्द्रिकायाम् उक्तं भावना एव अलौकिकः व्यापारः। अयं भावनाभिधानः अलौकिकः व्यापारः, अर्थात विभावानुभव भाव व्यभिचारिणां सह संभूय यत् भावनं वर्तते तेषां सहैव यत् भावनं वर्तते भावना वर्तते तो सहृदयः यः भवति विभावादीनां तथा भावनां करोति येन भावना रूपेण अलौकिकेन व्यापारेण तत्र सहृदयगतम् आनंदांशस्य आवरकम् अज्ञानं यत् वर्तते तत् अपसार्यते। अत्र प्रश्नः भवति भावनायाम् अत्र किं नाम अलौकिकत्वम् अस्ति येन एतादृशी भावना आनंदांशस्य आवरणं निराकरोति। तत्र भेदः अस्ति कारणभेदः। एतादृश्याः भावनायाः कारणं भवति काव्यम्। अतः काव्यं वर्तते लोकोत्तरम् अलौकिकम् अर्थात लोकात् उत्कृष्टं लोकोत्तरं भवति। तो लोकोत्तर काव्यजन्यत्वेन
एषा भावना या वर्तते, भावना रूपः यः अयं व्यापारः वर्तते स लोकोत्तरः वर्तते। पुनः कार्यदृष्ट्यापि लोकोत्तरत्वम् अस्मिन् व्यापारे भवति। अयं काव्यजन्यः यः व्यापारः स आनन्दरूपः यः अंशः वर्तते आत्मनः, तस्य आवरकं ज्ञानम् अपसारयति। एवं आवरण नाशकत्वम् अस्य व्यापारस्य वर्तते कार्यम्। तो अयं भावना रूपः व्यापारः यः अस्ति स व्यापारः लोकोत्तर काव्येन जन्यः अस्ति। एवं च आनन्दांशस्य आवरकस्य अज्ञानस्य अपसारकः अस्ति, अज्ञाननाशकः अस्ति। एवं आनन्दांशाज्ञान नाशकत्वेन लोकोत्तर काव्यजन्यत्वेन च अलौकिकत्वम् अत्र अस्ति। अतएव अलौकिकम् इति उक्तम्। अन्ये ये लौकिकाः पदार्थाः सन्ति ते पदार्थाः ये सन्ति घटपटादयः अन्ये धनपुत्रादयः पदार्थाः, तेषां या भावना भवति सा भावना विषयगतम् आवरकम् अज्ञानं दूरीकरोति। यदा घटस्य भावना तदा घटगतम् आवरणम् आवरकं यत् ज्ञानम् अज्ञानं वर्तते तस्य अपसारणं करोति। किन्तु काव्योपस्थाप्यानाम् अर्थानां या भावना वर्तते, अर्थात काव्य भावना या वर्तते, सा तु आनन्दांशस्यापि आवरकं यत् ज्ञानं वर्तते तदपि दवयति, तदपि अपसारयति, दूरी करोति। एवं कारणत्वेन कार्यत्वेन च अयम् अलौकिकः यः व्यापारः सोलौकिकः व्यापारः आवरण भंजकः भवति। आवरणापसारकत्वेन काव्यजन्यत्वेन च अत्र लोकोत्तरत्वं वर्तते इति अभिप्रायः वर्तते। एवं एतद् वाक्यं दीर्घम् अस्ति, अतः संपूर्णं वाक्यम् अद्य व्याख्यातुं न शक्यते। पुनः शेषः यः भागः स सोमवासरे अस्मिन्नेव समये व्याख्यास्यते।